राम राम राम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। शारदा शारदाम्बोजवदना वदनाम्बुजे, सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्, तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। असाध्य साधक स्वामिन् असाध्यं तव किं वद, रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं, प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं, पराशरात्मजं वन्दे शुकतातन्तपोनिधिम्। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं, सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि, आसीनमम्बुदश्याममायताक्षमलङ्कृतं, चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं, रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ओम विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः, भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी, श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी, श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी, श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीवासुदेवोऽभिरक्षतु वो नम इति। Ram Ram Ram. Welcome to all of you for today's class of learning to chant Vishnu Sahasranama Stotram. We are coming to the end of this course. There are few more shlokas left in the Phalashruti, and then we'll also have additional concluding shlokas that we'll be able to, in terms of, keep our first steps towards learning to chant Vishnu Sahasranama Stotram with right pronunciation. That is what the whole objective of this course was. Maybe we have kept one step. We have a long way to go. As all of you know, we have learned the Purva Pitika. We have learned the Sahasranama Stotram.
And then we are in the journey of learning Phalashruti. In Phalashruti, I guess we learned about 20 slokas or so. And then we will continue our journey in terms of learning the next few slokas. Before that, we'll do a just quick recap of the shlokas that we learned in Phalashruti, and then we will move forward from there. Shivani. Bhishma Uvacha. भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यन्तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाण्यतितिरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्तिः श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः स चन्द्रार्कनक्षत्रा हन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः
क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मः धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमञ्चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः. We had learned it till here. We will learn the next few slokas now. इमं स्तवं भगवतः इमं स्तवं भगवतः इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् विष्णोर्व्यासेन कीर्तितम् विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः पठेद्य इच्छेत् पुरुषः पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च श्रेयः प्राप्तुं सुखानि च श्रेयः प्राप्तुं सुखानि च इमं स्तवं भगवतः भामः प्राण स्तवं भगवतः विष्णोर्व्यासेन कीर्तितं विष्णोर्व्यासेन रेफा इज देयर विष्णोर्व्यासेन कीर्तितं पठेद्य महाप्राण पठेद्य इच्छेत् छ अगेन इज महाप्राण इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च ख महाप्राण दीर्घ ख सुखानि च इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं
विश्वेश्वरमजं देवम् विश्वेश्वरमजं देवम् जगतः प्रभुमव्ययम् जगतः प्रभुमव्ययम् जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् भजन्ति ये पुष्कराक्षम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति न ते यान्ति पराभवम् ॐ नम इति न ते यान्ति पराभवम् ॐ नम इति Vishweshwaramajam Devam. Then since Anuswara followed by Dakara, it will be Vishweshwaramajan Devam Jagataha Prabhumavyayam Bha Mahaprana and Ukara. Since here Jagataha Visarga followed by Pakara, Fa comes. Jagatah Prabhumavyayam Bhajanti Bha Mahaprana Ye Pushkaraksham Na Te Yanti Parabhavam. Bha is Mahaprana. विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् विश्वेश्वरमजं देवम् जगतः प्रभुमव्ययम् विश्वेश्वरमजं देवम् जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति विश्वेश्वरमजं देवम् जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति विश्वेश्वरमजं देवम् जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच पद्मपत्रविशालाक्ष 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 पद्मनाभसुरोत्तम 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 भक्तानामनुरक्तानाम् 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 त्राता भवजनार्दन त्राता भवजनार्दन त्राता भवजनार्दन पद्मपत्र विशालाक्ष शा is dirgha vishalaksh padmanabha bha in padma here the and ma here also half the and ma dma padma
पद्म पत्र विशालाक्ष पद्मनाभ भ महाप्राण सुरोत्तम. Surottama, ta is half ta and then full ta, so ta Surottama. Bhaktanam bha mahaprana kta bhaktanam anuraktanam, again kta bhaktanam anuraktanam trata bhava bha mahaprana janardana bhava janardana. Padmapatra vishalakša padmanabhasurottama. पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन. भक्तानामनुरक्तानां त्राता भव जनार्दन भक्तानामनुरक्तानां त्राता भव जनार्दन. अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन. अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन. अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन. श्रीभगवानुवाच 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 यो मान्नाम सहस्रेण यो मान्नाम सहस्रेण यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव स्तोतुमिच्छति पाण्डव स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सोऽहमेकेन श्लोकेन सोऽहमेकेन श्लोकेन स्तुत एव न संशयः. स्तुत एव न संशयः स्तुत एव न संशयः स्तुत एव न संशय ओन्नम इति. स्तुत एव न संशय ओन्नम इति स्तुत एव न संशय ओन्नम इति. यो माम नाम सहस्रेण, anuswara followed by nakara, hence additional nakara comes there. Yoman नाम सहस्रेण स्तोतुम इच्छति, छ महाप्राण, स्तोतुम इच्छति पांडव सोहमेकेन श्लोकेन स्तुत एव न संशयः. यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः. सोऽहमेकेन श्लोकेन स्तुत एव न
संशयः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। श्रीभगवानुवाच यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ओन्नम इति। श्रीभगवानुवाच यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ओन्नम इति। श्रीभगवानुवाच यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ओन्नम इति। व्यास उवाच व्यास उवाच व्यास उवाच वासनाद्वासुदेवस्य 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 वासितं भुवनत्रयम् वासितं भुवनत्रयम् वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि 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 वासुदेव नमोऽस्तु ते। वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तुत ओन्नम इति। श्रीवासुदेव नमोऽस्तुत ओन्नम इति। श्रीवासुदेव नमोऽस्तुत ओन्नम इति। वासनात् वासुदेवस्य वासितं भुवनत्रयम् वासितं भुवनत्रयम्. In some books, in some texts, it is Vasitam te Jagatrayam. Both are correct, both have the same meaning, but that's also correct. It is just a Pathveda. So we have learnt it as Vasitam Bhunatrayam. So we will continue in the same. But if in other text, if you are following or if you have learnt as Vasitam te Jagatrayam, that is also correct. Vasitam te Jagatrayam. That's also you can chant. That is also okay. Here we learn it as Vasitam Bhuvanatrayam. Bha Mahaprana Bhuvanatrayam. सर्वभूतनिवासोऽसि सर्वभूभा महाप्राण सर्वभूतनिवासोऽसि वासुदेव नमोस्तुते. वासुदेव नमोस्तुते. Te is ekara, always ekara is always dirgha. वासनाद्वासुदेवस्य वासितं भुवनत्रयम्. वासनाद्वासुदेवस्य वासितं भुवनत्रयम् वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते. सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते. सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते. व्यास उवाच वासनाद्वासुदेवस्य
वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त ॐ नम इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त ॐ नम इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त ॐ नम इति। पार्वत्युवाच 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 केनोपायेन लघुना केनोपायेन लघुना केनोपायेन लघुना विष्णोर्नाम सहस्रकम् विष्णोर्नाम सहस्रकम् विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यम् पठ्यते पंडितैर्नित्यम् पठ्यते पंडितैर्नित्यम् श्रोतुमिच्छाम्यहं प्रभो श्रोतुमिच्छाम्यहं प्रभो श्रोतुमिच्छाम्यहं प्रभो। केनोपायेन लघुना घमः प्राण लघुना विष्णोर्नाम सहस्रकं विष्णोर्नाम रेफा इज देयर विष्णोर्नाम सहस्रकं पठ्यते ठामः प्राण पंडितैर्नित्यं आफ्टर तै रेफा इज देयर पंडितैर्नित्यं श्रोतुमिच्छाम्यहं श्रोतुम् इच्छामि छामः प्राण श्रोतुमिच्छाम्यहं प्रभो भ इज अगेन महाप्राण केनोपायेन लघुना विष्णोर्नाम सहस्रकम् केनोपायेन लघुना विष्णोर्नाम सहस्रकम् केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो पठ्यते पंडितैर्नित्यम् श्रोतुमिच्छाम्यहं प्रभो पठ्यते पंडितैर्नित्यम् श्रोतुमिच्छाम्यहं प्रभो। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यम् श्रोतुमिच्छाम्यहं प्रभो। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यम् श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच
ईश्वर उवाच ईश्वर उवाच श्रीराम राम रामेति श्रीराम राम रामेति श्रीराम राम रामेति रमे रामे मनोरमे रमे रामे मनोरमे रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् सहस्रनाम तत्तुल्यम् सहस्रनाम तत्तुल्यम् रामनाम वरानने राम नाम वरानने राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति श्रीराम नाम वरानन ॐ नम इति श्रीराम नाम वरानन ॐ नम इति simple shloka, powerful shloka. There is no Mahaprana at all here. Shri Rama, Rama, Rameti, Rame, Rame, Manorame, Sahasranama, Tattulyam. Here, half the and then full the. So hence it is Tattulyam. Tattulyam, Lya, Tattulyam, Rama, Nama, Varanane. श्रीराम राम रामेति रमे रामे मनोरमे श्रीराम राम रामेति रमे रामे मनोरमे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने सहस्रनाम तत्तुल्यं राम नाम वरानने सहस्रनाम तत्तुल्यं राम नाम वरानने ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम नाम वरानन ॐ नम इति ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये नमोऽस्त्वनन्ताय सहस्रमूर्तये नमोऽस्त्वनन्ताय सहस्रमूर्तये
सहस्रपादाक्षि शिरोरुबाहवे सहस्रपादाक्षि शिरोरुबाहवे सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रनाम्ने पुरुषाय शाश्वते सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नम इति सहस्रकोटियुगधारिणे ॐ नम इति सहस्रकोटियुगधारिणे ॐ नम इति ब्रह्मोवाच नमोस्त्वनन्ताय स्त्व हाफ् स हाफ् त व स्त्व नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने म्ने म and न नाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे धामः प्रणधारिणे नमः ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नम इति ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नम इति ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नम इति
imam stavam bhagavataha Vishnorvyasena kirtitam Pathedya ichet purushaha Shreyah praptum sukhani cha Vishveshwaramajam devam Jagatah prabhumavyayam Bhajanti ye pushkaraksham Nate yanti parabhavam Nate yanti parabhavam Om Nama iti Arjuna uvacha Padmapatra Vishalaksha Padmanabhasurottama Bhaktanamanuraktanam Trata Bhavajanardana Shri Bhagavanuvacha Yoman Nama Sahasrena Stotumichhati Pandava Sohamekena Shlokena Stuta eva na samshayah Stuta eva na samshaya Om Nama iti Vyasa uvacha Vasanadvasudevasya Vasitam bhuvanatrayam Sarvabhuta nivasosi Vasudeva namostute Shri Vasudeva namostuta Om Nama iti Parvatyuvacha Kenopayena laghuna Vishnor nama sahasrakam Pathyate panditair nityam Shrotumichhamyaham prabho Ishvara uvacha Shri Rama Rama Rameti Rame Rame Manorame Sahasranama Tattulyam Ramanama Varanane Shri Rama Rama Rameti Rame Rame Manorame Sahasranama Tattulyam Ramanama Varanane Shri Rama Rama Rameti Rame Rame Manorame Sahasranama Tattulyam Ramanama Varanane Shri Rama Nama Varanana Om Nama iti Brahmovacha Namostvanantaya Sahasramurtaye Sahasrapadakshi Shirorubahave Sahasranamne Purushaya Shashvate Sahasrakoti Yugadharine Namaha Sahasrakoti Yugadharine Om Nama iti. We'll stop our today's class for new shlokas here. If there are any questions, I can answer those. Just as a heads up, as we come closer to the end of this course, there are, I guess, 4 or 5 more shlokas in the Phalashruti. And then we also have additional concluding shlokas that will be another about 10 or so. So with Bhagavat Prerepane, maybe we will be able to finish the class in next 2 classes or so. But before that, maybe we'll definitely have 1 or 2 more practice classes where you will be able to practice Phalashruti also, so that we'll be able to do it. And then one class maybe we'll also have, if there are any questions on shlokas pronunciation, or if you want to share any feedback in the class, or if you want to share your experience,
We'll also dedicate one class for it where it will be more of interaction, you talking and we listening. So the feedback or your experience will talking about it. So that will be the third class, and maybe maybe one or two more class of practice. So hopefully with able to about next 3 to 4 classes, we should be able to conclude. The with Bhagavad Anugraha, we'll try if we can conclude by Vaikuntha Ekadashi, which is on 10th of January. And then we will try to do a Parayanam on Vaikuntha Ekadashi, which is, even though I guess I'm not sure which day is falling. Let me just see now. It is on a Friday. But however, even though we don't have a class on Friday, maybe on that day at a different time we will try to do, or maybe in the same time we'll try to do a Parayanam. It is always good to do the Parayanam on Vaikuntha Ekadashi day, which of Vishnu Sahasranama. We'll try to do one Parayanam. We'll try to do. We'll keep you informed about what the timings, etc. And then post that, maybe we'll try to conclude this batch of learning to chant Vishnu Sahasranama Stotram. So that is what is here coming up. So please ensure that you attend all the classes of next few classes and also do the practice session. I'll see if there are any questions. You can go ahead and type your questions. I'll stop sharing so that I'll be able to see and see any questions. Slides are not updating. Oh, slides are not updated, is it? I will check that and then I'll ask them to update. I'm sorry for it. So however, I guess you should be able to see on YouTube the recording. I'll ask them to I'll ask the team to upload the slides. Karanyasa, Hadiyanyasa is not available in the Purva Pitika as you have said in the previous class. Karanyasa. So if you go, अस्य श्री विष्णोर्दिव्यसहस्रनाम स्तोत्र महामंत्रस्य श्री वेदव्यासो भगवान ऋषि अनुष्टुप छंदः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धो भानुरति बीजं शंखभृन्नं दकी चक्रीत कीलकं शान गदन्वा गधाधरैत्यस्त्रं रथांगपाणि रक्षोभीति नेत्रं. That is what we will do it as the Karanyasa and Hridayanyasa. Some of it is available, a different version of it is available in the original text. It is not there. We are not keeping that as part of this this course. So for now, I guess my request is that we will keep only that for the chanting. For this chanting, we will keep only that as the as part of the Karanyasa, Hridayanyasa for it. Then can you please scroll up a bit? Not able to see the meanings. Oh, I'm sorry for it. Hope I saw it only now. Hopefully you should be able to see it. Yellow highlights indicative of what? Oh, good question. I guess we covered this in the first few classes. Yellow, wherever there is Anuswara followed by Vyanjana, there is a slightly change of the way Anuswara is pronounced. That is where it is yellow color. So wherever there is a yellow highlight, you should understand that there is a Anuswara followed by, and there should be a slight way you have look at focus on in terms of how to chant. That is what the yellow highlight indicates. It seems to be invisible. So even though if we raise our hands, it seems to be invisible by you. Sometimes I guess that issue is still there, that if you raise hands, it is not available. But anyhow, I'm not, today I have not asked for raising hands. But if you write the questions, I guess I should be able to. But maybe either in the next class or week after that, it will be for asking any questions or talking. So we should be able to raise the hand. Today I'm not actually looking at raising the hands, or I have not enabled it, I guess. So you'll not be able to. So that should be okay. But either the next class or the week after, we will have enabled that, and then you'll be able to raise the hands and then ask question or do the practice. Guess we did that 2 weeks before when
Many people raised their hands and did the practice. We will do that in the coming classes. Okay, with that we'll end our today's class. We'll meet in next class with for the few shlokas and the additional concluding shlokas. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. Om Shanti Shanti Shanti. Ram Ram Ram. See you all in the next class.